हरिः ओम श्री गुरुभ्यो नमः. These shlokas are recorded by separating the stanza word by word for easy learning. Please share your feedback in the comment. Kindly subscribe and share to others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaya. श्रीमन्नारायणीयं दशकं 41 श्लोका 3 त्वत्पीतपूतस्तन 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 तच्छरीरात् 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 त्वत्पीतपूतस्तनतच्छरीरात् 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 समुञ्चलन् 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 उच्चतरः हि धूमः उच्चतरः हि धूमः उच्चतरो हि धूमः उच्चतरो हि धूमः उच्चतरो हि धूमः समुच्चलन्नुच्चतरो हि धूमः समुच्चलन्नुच्चतरो हि धूमः समुच्चलन्नुच्चतरो हि धूमः त्वत्पीतपूतस्तनतच्छरीरात् समुच्चलन्नुच्चतरो हि धूमः त्वत्पीतपूतस्तनतच्छरीरात् समुच्चलन्नुच्चतरो हि धूमः त्वत्पीतपूतस्तनतच्छरीरात् समुच्चलन्नुच्चतरो हि धूमः शङ्काम् अधात् शङ्कामधात् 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 अगरवः किम् एषः अगरवः किम् एषः अगरवः किमेषः अगरवः किमेषः अगरवः किमेषः शङ्कामधात् अगरवः किमेषः शङ्कामधाधागरवः किमेषः शङ्कामधाधागरवः किमेषः शङ्कामधाधागरवः किमेषः किं चान्दनः किं चान्दनः किं चान्दनः गौल्गुलवः अथवा इति गौल्गुलवः अथवा इति गौल्गुलवोऽथवेति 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 किं चान्दनो गौल्गुलवोऽथवेति किं चान्दनो गौल्गुलवोऽथवेति किं चान्दनो गौल्गुलवोऽथवेति शङ्कामधादागरवः किमेषः किं चान्दनो गौल्गुलवोऽथवेति शङ्कामधाधागरवः किमेषः किं चान्दनो गौल्गुलवोऽथवेति शङ्कामधादागरवः किमेषः किं चान्दनो गौल्गुलवोऽथवेति त्वत्पीतपूतस्तनतच्छरीरात् समुच्चलनुच्चतरो हि धूमः शङ्कामधादागरवः किमेषः किं चान्दनो गौल्गुलवोऽथवेति त्वत्पीतपूतस्तनतच्छरीरात् समुच्चलन्नुच्चतरो हि धूमः शङ्कामधादागरवः किमेषः किं चान्दनो गौल्गुलवोऽथवेति
त्वत्पीतपूतस्तनतच्छरीरात् समुच्छलन्नुच्चतरो हि धूमः शङ्कामधादागरवः किमेषः किं चान्दनो गौल्गुलवोऽथ वेति त्वत्पीतपूतस्तनतच्छरीरात् समुच्छलन्नुच्चतरो हि धूमः शङ्कामधादागरवः किमेषः किं चान्दनो गौल्गुलवोऽथ वेति त्वत्पीतपूतस्तनतच्छरीरात् समुच्छलन्नुच्चतरो हि धूमः शङ्कामधादागरवः किमेषः किं चान्दनो गौल्गुलवोऽथ वेति त्वत्पीतपूतस्तनतच्छरीरात् समुच्छलन्नुच्चतरो हि धूमः शङ्कामधादागरवः किमेषः किं चान्दनो गौल्गुलवोऽथ वेति